नमस्सर्वेभ्यः अद्य लघुसिद्धान्तकौमुद्याः समासप्रकरणे अष्टादशः पाठः बहुव्रीहिसमासस्य आरम्भं कुर्मः। समासविधानं तत्र पूर्वनिपातः कथम् इत्यादि पश्यामः। येनाक्षरसमाम्नायमधिगम्य महेश्वरात् कृत्स्नं व्याकरणं प्रोक्तं तस्मै पाणिनये नमः। वाक्यकारं वररुचिं भाष्यकारं पतञ्जलिं पाणिनिं सूत्रकारं च प्रणतोऽस्मि मुनित्रयं। नत्वा सरस्वतीं देवीं शुद्धां गुण्यां करोम्यहं पाणिनीयप्रवेशाय लघुसिद्धान्तकौमुदीम्। बहूनि दिनानि अतीतानि, अतः एतावता किं किम् अधीतम् इति किञ्चित् स्मृत्वा अग्रे गच्छामः। समासः प्राधान्येन चतुर्विधः इति कथ्यते, अव्ययीभावः, तत्पुरुषः, बहुव्रीहिः, द्वन्द्वः इति। एतत् संज्ञा विनिर्मुक्तः केवलसमासः अपि कश्चिदस्ति। तत्र लघुसिद्धान्तकौमुद्याम् आदौ केवलसमासप्रकरणे पीठिकारूपेण किञ्चित् अधीतं, समासविधानं, समासप्रक्रिया इत्येते अंशाः दृष्टाः। पीठिकायां समासः नाम कः, समसनं समासः, बहूनां पदानां एकपदीभवनं समासः इति कथ्यते, समासप्रभेदाः के इति ज्ञातवन्तः। समासे प्राधान्यनिर्णयः कथं भवति, क्रियया गुणेन सह वा अन्वये कृते यस्य पदार्थस्य अन्वयः भवति तत् प्रधानम् इति ज्ञातवन्तः। भिन्नेषु समासेषु सामान्यतः कस्य पदार्थस्य प्राधान्यम् इत्यपि ज्ञातम्। प्रायेण तत्पुरुषसमासे उत्तरपदार्थस्य, अव्ययीभावे पूर्वपदार्थस्य, द्वन्द्वे उभयोः, बहुव्रीहौ अन्यपदार्थस्य प्राधान्यम् इति ज्ञातम्। समर्थः पदविधिः इति समासप्रकरणे सर्वत्रापि सामर्थ्यम् अपेक्ष्यते, यथा सन्धि करणे संहितायाः अपेक्षा भवति, एवं समासकरणे सामर्थ्यस्य अपेक्षा भवति। सामर्थ्यं द्विविधं, तत्र वाक्ये परस्परान्वयः व्यपेक्षा इति कथ्यते, समासेन तदर्थ अभिधानस्य सामर्थ्यं तु एकार्थीभावसामर्थ्यम् इति कथ्यते। यत्र एकार्थीभावसामर्थ्यं विद्यते तत्रैव समासः भवति। समासाधिकारः अष्टाध्याय्यां प्राक्कडारात् समासः इत्यारभ्य द्वितीयाध्यायस्य प्रथमपादे द्वितीयपादे च समासानां विधानं क्रियते। तत्र तत्र मध्ये अव्ययीभावः, तत्पुरुषः, बहुव्रीहिः इत्यधिकारः अपि अस्ति। वृत्तिविग्रहयोः अर्थः अपि ज्ञातः। वृत्तिः पञ्चधा भवति, कृत्तद्धितसमास एकशेष सनाद्यन्तधातुरूपाः पञ्चवृत्तयः भवन्ति। परार्थाभिधानं वृत्तिः इति वृत्तेः सामान्यलक्षणं। वृत्तेः अर्थबोधनार्थं यद्वाक्यम् उपयुज्यते तदेव विग्रहवाक्यम् इति कथ्यते। तत्र लौकिकविग्रहः, अलौकिकविग्रहः इति द्वेधा भवति। सामान्यतः लोके अर्थबोधार्थं सीतायाः पतिः कृष्णस्य समीपम् इत्यादि यदुपयुज्यते तद्वाक्यं लौकिकं विग्रहवाक्यं। प्रकृतिप्रत्ययविभागसहितं यत् प्रदर्श्यते, सीताङ्गस् पतिसु इति अथवा कृष्णाङ्गस् उपासु इति, तदेव शास्त्रीयं विग्रहवाक्यम् अथवा अलौकिकं विग्रहवाक्यं भवति। अलौकिकविग्रहवाक्यम् आश्रित्य एव अस्माभिः प्रक्रिया प्रदर्श्यते। समासविधानं पश्यामः चेत् सहसुपा इति वस्तुतः अधिकारसूत्रं, सुबन्तेन सुबन्तं सुबन्तेन समस्यते इति समासस्य सामान्यनियमः। किन्तु यत्र शिष्टप्रयोगः अस्ति, समासविधानार्थं सूत्रान्तरं न विद्यते,
तत्र सहसुपा इत्यनेन अस्माभिः समासः उच्यते, स एव केवलसमासः इत्यपि कथ्यते। वार्तिकमपि अस्ति इवेन समासः विभक्तिलोपश्च इति। समासस्य सामान्यप्रक्रियां स्मरामः, समासविधानं सूत्रेण वार्तिकेन वा भवति। तत्र अलौकिकविग्रहवाक्ये दृष्टे उभयोः सुबन्तयोः सुप् प्रत्ययः भवति, तस्य सुप्रत्ययस्य सुपो धातुप्रातिपदिकयोः इत्यनेन लुक् भवति, यतोहि समासे कृते सम्पूर्णस्य समुदायस्य कृत्तर्जितसमासश्च इत्यनेन प्रातिपदिकसंज्ञा भवति। प्रातिपदिक अवयवस्य सुपः लुक् भवति इति उक्तत्वात् पूर्व उत्तरपदाभ्यां विद्यमानस्य सुप्रत्ययस्य लोपः भवति, समासस्य प्रातिपदिकसंज्ञाम् आश्रित्य एव लोपः भवति। ततः समस्तपदात् पुनः सुबुत्पत्तिः भवति, तस्य प्रातिपदिकसंज्ञा अस्ति इत्यतः पुनः सुबुत्पत्तिः भवति। मध्ये पूर्वनिपातादिकं द्रष्टव्यं भवति। ततः वयम् अव्ययीभावसमासं दृष्टवन्तः। अव्ययीभावसमासे समासविधानम् अव्ययं विभक्तिसमीपसमृद्धिवृद्ध्यर्थाभावात्यया सम्प्रति शब्दप्रादुर्भाव पश्चाद्यथा अनुपूर्व्य योगपद्य सादृश्यसम्पत्तिसाकल्यान्तवचनेषु इति सूत्रेण क्रियते। परीक्षायां लिखितं तथैव विस्मृतमपि स्यात्, अतः पुनः स्मरामः। तेन सूत्रेण विभक्त्यादिषु अर्थेषु विद्यमानम् अव्ययं समर्थेन सुबन्तेन समस्यते इति कथ्यते। नदीभिश्च इत्यपि अपरं सूत्रमस्ति, यत्र संख्यावाचकं पदं नदीवाचकैः पदैः सह अव्ययीभावसमासं प्राप्नोति। सूत्रद्वयमेव अस्माभिः दृष्टम्। अव्ययीभावसमासे सामान्यतः अव्ययस्य पूर्वनिपातः भवति। प्रथमानिर्दिष्टं समास उपसर्जनम् इत्यनेन समाससूत्रे प्रथमाविभक्तौ निर्दिष्टस्य उपसर्जनसंज्ञा भवति, तस्य पूर्वनिपातः अपि भवति। उपसर्जनं पूर्वम् इत्यनेन सुपोधातुप्रातिपदिकयोः इत्यनेन सुपः लुग् भवति। अव्ययीभावसमासस्य नपुंसकत्वात् ह्रस्वो नपुंसके प्रातिपदिकस्य इत्यनेन ह्रस्वः भवति। यदि अदन्तः अव्ययीभावसमासः तत्र नव्ययीभाव रतो अम्त्वपञ्चम्याः इत्यनेन प्रत्ययस्य अमादेशः भवति। यदि सः इति पूर्वपदमस्ति तत्र सः इत्यस्य स इति आदेशः भवति अव्ययीभावे चाकाले इति। एते प्रक्रियाविशेषाः। समासान्ताः इति प्रत्ययाः सन्ति, तद्धितप्रत्ययाः ये समासस्य अन्ते योज्यन्ते। अव्ययीभावसमासे शरदादिभ्यः अन्नन्तात् अव्ययीभावात् जयन्ताच्च समासान्तः भवति इति ज्ञातवन्तः। ततः तत्पुरुषसमासप्रकरणं दृष्टं। तत्पुरुषसमासे सामान्यः, कर्मधारयः, द्विगुः, नैप्रभृतयः इति चतुर्धा प्रभेदाः सन्ति। द्वितीया, तृतीया, चतुर्थी, पञ्चमी, षष्ठी, सप्तमी इति सामान्यतत्पुरुषस्य प्रभेदाः। तत्रैव षष्ठीसमासस्य अपवादत्वेन पूर्वापराधरोत्तरम् एकदेशे नैकाधिकरणे इति एकदेशिसमासः अपि उच्यते, यस्यैव प्रथमा तत्पुरुषः इत्यपि व्यवहारः अस्ति। कर्मधारयसमासे नवप्रभेदाः विद्यन्ते, तेषु त्रयाणां विधायकानि सूत्राणि दृष्टानि, विशेषणं विशेष्येण बहुलम्, उपमानानि सामान्यवचनैः दिक्संख्ये संज्ञायाम् इति। द्विगुसमासः तद्धितार्थोत्तरपदसमाहारे च इत्यनेन दिग्वाचकानां संख्यावाचकानां च समासे कृते संख्यापूर्वो द्विगुः, यत्र एतेषु अर्थेषु संख्यावाचकं पदं पूर्वपदं भवति सः द्विगुसमासः भवति। उदाहरणानि अपि दृष्टानि। नञ् इत्यनेन नञ्समासः, कु गति प्रादयः इत्यनेन एते त्रयः समासाः, उपपदमतिङ् इत्यनेन उपपदसमासश्च विधीयते। सर्वत्र समासविधानं, तत्पुरुषे अन्ये समासान्ताः, लिङ्गविशेषाः च
अस्माभिः ज्ञाताः। अग्रिमः समासप्रभेदः अस्ति बहुव्रीहिसमासः। बहुव्रीहिसमासस्य संज्ञाधिकारसूत्रमस्ति शेषो बहुव्रीहिः इति। शेषः बहुव्रीहिः इति पदद्वयमस्ति। समासः सुप् सुपा इत्यादि सामान्यं सर्वम् अनुवर्तते। अनेन संज्ञा दीयते बहुव्रीहिः इति संज्ञा। अथ बहुव्रीहिः अधिकारोऽयं प्राक् द्वन्द्वात् इति सूत्रार्थः। चार्थे द्वन्द्वः इति ऊनत्रिंशेन सूत्रेण, सो 229 इस् चार्थे द्वन्द्वः। सो प्राक् द्वन्द्वात् इतः आरभ्य अष्टाविंश सूत्रपर्यन्तमपि बहुव्रीहिः इति अधिकारः अनेन सूत्रेण दीयते। संज्ञासूत्रम् अधिकारसूत्रमपि। अत्र शेषः इत्यस्ति, अस्य पदार्थस्य विशेषः अस्ति, अग्रिमसूत्रे जानीमः। अग्रिमं वस्तुतः बहुव्रीहि समासविधायकं सूत्रमस्ति अनेकम् अन्यपदार्थे इति। शेषो बहुव्रीहिः इत्यनेन समासविधानं न क्रियते, केवलं संज्ञा अधिकाररूपेण दीयते। समासविधायकं सूत्रमस्ति अनेकम् अन्यपदार्थे इति। अनेकम् अन्यपदार्थे इति पदद्वयम्, अनेकम् इति प्रथमान्तम्, अन्यपदार्थे इति सप्तम्यन्तं पदम्। शेषः बहुव्रीहिः इत्यधिकारः समासः सुप् सुपा इत्यादि, इदं विधिसूत्रं येन बहुव्रीहिसमासः विधीयते। अनेकं प्रथमान्तम् अन्यस्य पदस्य अर्थे वर्तमानं वा समस्यते सः बहुव्रीहिः इति सूत्रार्थः। अत्र एकत्र एव सूत्रे एव अन्यपदार्थे इति स्पष्टं दीयते। अन्यत्र यदा अस्माभिः पूर्वपदार्थस्य प्राधान्यम्, उत्तरपदार्थस्य इत्यादि उच्यते, सः सामान्यनियमः, सूत्रे नास्ति। अन्यपदार्थस्य प्राधान्यं तु सूत्रेणैव उच्यते, अन्यस्य पदस्य अर्थे वर्तमानम्। सो अत्र समासे अन्तर्भूतानि यानि पदानि तेभ्यः भिन्नस्य अर्थस्य प्राधान्यं भवति बहुव्रीहिसमासे। अनेकम् इत्यस्ति अनेकं सुबन्तम्। प्रथमान्तम् इत्यस्ति, प्रथमान्तम् इति कथं लभ्यते इति पश्यामः चेत्, शेषः इति अधिकारः अस्ति, शेषो बहुव्रीहिः इत्यत्र। शेषः नाम कः? व्याकरणे बहुत्र शेषपदार्थः उपयुज्यते, षष्ठीशेषे इत्यादि। शेषः इत्यस्य उक्तात् अन्यः शेषः इति परिभाषा। उक्तात् अन्यः, एतावत्पर्यन्तं यद्यदुक्तं तद्विहाय अन्यत् सर्वमपि शेषपदार्थेन गृह्यते इति सामान्यनियमः। अत्र समासप्रकरणे एतावता किम् उक्तम् इति चेत्, द्वितीया श्रितातीतपतितगतात्यस्तप्राप्तापन्नैः, तृतीया तत्कृतार्थेन गुणवचनेन, चतुर्थी तदर्थार्थबलिहितसुखरक्षितैः, पञ्चमी भयेन, षष्ठी सप्तमी शौण्डैः इत्येवं षण्णां विभक्तीनां नाम्ना निर्देशः सूत्रकारेण कृतः। द्वितीयान्तस्य समासः भवति तृतीयान्तस्य इत्येवं सर्वाः विभक्तीः निर्दिश्य समासः विहितः। प्रथमा इत्युक्त्वा कोऽपि समासः न विहितः। प्रथमान्तस्य समासः भवति इति कुत्रापि नास्ति, अन्यासां विभक्तीनामेव समासः विहितः। अतः अत्र उक्ताद् अन्यः नाम प्रथमान्तः शेषपदार्थेन गृह्यते। शेषः इत्युक्ते प्रथमान्तः इत्यर्थः। किमर्थं सः अर्थः? एतावत्पर्यन्तम् अन्यासां विभक्तीनां समासाः विहिताः, प्रथमा इति निर्दिश्य न कोऽपि समासः विहितः। अतः शेषः इत्यस्य प्रथमान्तम्, अत एव अनेकं प्रथमान्तम्
अन्यस्य पदस्य अर्थे वर्तमानं वा समस्यते सः बहुव्रीहिः इत्यर्थः स्वीक्रियते। तत्र बहुव्रीहिसमासस्य उदाहरणानि पश्यामः चेत् प्राप्तम् उदकं यं सः प्राप्तोदकः ग्रामः। तत्र द्वितीयं पदं समासस्य अवयवः न, तत्र अन्यपदार्थः कः इति निर्देशः अपेक्ष्यते, अतः अन्यत् किमपि पदम् उपयुज्यते। वस्तुतः समासः तु प्राप्तोदकः इत्येव। कः अर्थः? प्राप्तम् उदकं यं सः, उदकं प्राप्तं, तत्र प्राप्तम् इति कर्त्रर्थे क्तप्रत्ययः। रामः वनं गतः, तत्र रामः गतः, गतः इत्युक्ते गतवान् इत्यर्थः। एवमेव अत्र प्राप्तम् इत्युक्ते प्राप्तवत्। किं प्राप्तवत्? जलं प्राप्तवत्। वाट् डिड् इट् रीच्? ग्रामं प्राप्तवत्। अतः ग्रामः अत्र कर्म। सो प्राप्तोदकः मीन्स् दट् टु विच् वाटर् हेस् रीच्ड्। पूर्वं तत्र जलस्य उपस्थितिः नासीत्, जलम् इदानीं तं ग्रामं प्रति आगतम् इत्यर्थः। कदाचित् नूतनं पैप्लैन् निर्मितं, येन अत्र ग्रामः उदकं न प्राप्नोति, उदकमेव ग्रामं प्राप्नोति। सो वाटर् इस् कमिङ्ग् टु द विलेज्, वाटर् इस् द कर्ता, द कर्म इस् ग्राम, द विलेज्। सो दट् टु विच् वाटर् हेस् रीच्ड्, प्राप्तम् उदकं यं सः प्राप्तोदकः ग्रामः। ऊढः रथः येन सः, रथः ऊढः, ऊढः इस् केरीड् और् दट् विच् इस् टेकन् बै विच्, ऊढरथः अनड्वान्, अनड्वान् इत्यस्य वृषभः इत्यर्थः। सो एन् आक्स् विच् बेर्स् द कार्ट् इस् काल्ड् ऊढरथः, ऊढरथः अनड्वान्, ऊढः रथः येन सः। सो अत्र ऊढरथः इत्यस्य अर्थः भिन्नः, ऊढशब्दार्थात् रथशब्दार्थात् भिन्नः वृषभः समासेन गम्यते। अत एव बहुव्रीहिः अन्यपदार्थप्रधानः। उपहृतः पशुः यस्मै सः, उपहृतः इस् आफर्ड् इत्यर्थः। फार् हूम्? सो इन् अ सेक्रिफैस्, सो फार् हूम् द पशु इस् sacrificed? Upahrita pashu rudraha, atra samasta padam bhavati upahrita pashuhu iti. Upahrita pashu, sarvatra prakriya atyantam sarala. Bahuvrihi samase prakriyayam visheshah nasti, sarvatra prathamantam. So prapta su udaka su anekamanya padarthe ityanena samasaha supodhatu pratipadikayoho iti subluki prapta udaka आद्गुणे इति गुणसन्धिः, प्राप्तोदक, तत्र ग्रामः इत्यत्र इत्यस्य प्राधान्यात् पुल्लिङ्गे भवति। प्राप्तोदक सु ससजुषोरुः खरवसानयोर्विसर्जनीयः प्राप्तोदकः। यदि तत्रैव नगरी इति भवति प्राप्तोदका नगरी, प्राप्तोदकं गृहम्। सर्वे बहुव्रीहि समासाः लिङ्गत्रये अपि भवन्ति। सो बै डिफाल्ट् आल् बहुव्रीहि समासस् केन् बि यूस्ड् इन् आल् त्री लिङ्गस् डिपेण्डिङ्ग् आन् वाट् इस् द अन्यपद, बिकास् यु आर् आल्वेस् रेफरिङ्ग् टु द अन्यपदार्थ, डिपेण्डिङ्ग् आन् द विशेष्य बहुव्रीहि समासः विशेषणं भवति। विशेष्यस्य यल्लिङ्गं यद्वचनं या विभक्तिः, तल्लिङ्गं तद्वचनं सा विभक्तिः विशेषणस्य। अतः प्राप्तोदकानि गृहाणि, प्राप्तोदकाः नगर्यः इत्यादि सर्वेषु लिङ्गेषु सर्वेषु वचनेषु प्रयोगः कर्तुं शक्यते। तत्र विशेष्यस्य ज्ञानम् अपेक्षितम्। एवमेव ऊढरथः,
ऊढ़सु रथ सु सुपोधातु प्रातिपदिकयोः ऊढ़ रथ ऋत्वं विसर्गः ऊढ़ रथः। उपहृत पशुः तत्र उपहृत पशु सु रुद्रः यत्र रुद्रः इत्यस्ति ससजुषोरुः इति क्रियते उपहृत पशुर् रुद्रः रोरि इत्यनेन रेफस्य लोपः उपहृत पशु रुद्रः ढ्रलोपे पूर्वस्य दीर्घोणः इत्यनेन दीर्घे उपहृत पशूरुद्रः इति प्रयोगः समस्तपदं तु उपहृत पशुः इत्येव उद्धृतः ओदनः यस्मात् सः यस्मात् पात्रात् अन्नम् उद्धृतं तत् पात्रम् उद्धृत ओदनम् उद्धृत ओदन वृद्धिसन्धौ उद्धृत ऊदन स्थाली इत्यस्ति अतः स्त्रीलिङ्गे भवति उद्धृत ऊदना स्थाली पीतम् अम्बरं यस्य सः प्रसिद्धः पीताम्बरः हरिः यस्य अम्बरं वस्त्रं पीतं पीतवर्णे भवति सः पीताम्बरः वीराः पुरुषाः यस्मिन् सः वीरपुरुषकः ग्रामः वस्तुतः अत्र वीरपुरुष इत्येव भवति क इति समासान्तप्रत्ययः अग्रे वयं प्रत्ययस्य विषये जानीमः वीरपुरुषः ग्रामः इत्यपि उच्यते तदपि साधु वीरपुरुषकः इत्यपि भवति क इत्यस्ति चेत् सः समासान्तप्रत्ययः एवम् अत्र अन्यपदार्थस्य अन्यपदार्थः भिन्नाभिः विभक्तिभिः सम्बद्धः भवति अनेन सह अतः तत्र द्वितीयार्थबहुव्रीहिः यत्र अन्यपदार्थः द्वितीया विभक्त्या सम्बद्धः अस्ति सः द्वितीयार्थबहुव्रीहिः एवं तृतीयार्थबहुव्रीहिः चतुर्थ्यर्थबहुव्रीहिः इत्यादि व्यवहारः अस्ति अत्र सर्वत्र द्वितीया तृतीया चतुर्थी इति अन्यपदार्थस्य विभक्तिनिर्देशः अन्यपदार्थः अनेन कथं सम्बध्यते इति समासे विद्यमानानि पदानि तु सर्वत्र प्रथमान्तानि एव पदद्वयमपि प्रथमान्तम् समासे यद्यत् पदं यथा प्राप्त उदक स्वप्राप्तम् उदकम् इति प्रथमान्तम् ऊढः रथः उपहृतः पशुः उद्धृतः ओदनः पीतम् अम्बरं वीराः पुरुषाः समासघटकपदानि सर्वदा प्रथमान्तानि अन्यपदार्थस्य सम्बन्धं गृहीत्वा द्वितीयार्थबहुव्रीहिः तृतीयार्थबहुव्रीहिः इत्यादि व्यवहारः अस्ति अयं सर्वोऽपि बहुव्रीहिः समानाधिकरणबहुव्रीहिः किमर्थं पदद्वयमपि समानविभक्तौ अस्ति प्रथमाविभक्तौ एव अस्ति इत्यतः समानाधिकरणबहुव्रीहिः इत्यपि व्यवहारः अस्ति केऽपि प्रश्नाः सन्ति वा मातंगी अका ऐ जस्ट वंडर दैट अन्यस्य पदस्य अर्थे विद्यमानं कुड यू प्लीज एक्सप्लेन दैट वन्स मोर तत्र बहुव्रीहि समासे प्रथमान्तपदमस्ति किन्तु समासस्य अर्थः अन्यपदस्य अर्थः सो अन्यस्य पदस्य अर्थे वर्तमानम् अनेकं प्रथमान्तं सो मल्टिपल् प्रथमान्तस् विच् टुगेदर् कन्वे अ मीनिङ्ग् अदर् देन् देर् मीनिङ्ग् सो दे कम्बैन् इन् अ बहुव्रीहि समास सो अत्र यदा समासः क्रियते तत्र ऊढः रथः इति प्रथमान्तम् अस्ति तयोः समासे कृते
रथशब्दात् ऊढशब्दात् भिन्नः कश्चित् अर्थः प्रतीयते, वृषभः इत्यर्थः प्रतीयते। ओके अका, अन्ये केऽपि प्रश्नाः? एवम् एषः समानाधिकरणबहुव्रीहिः। तत्र एतद् द्रष्टव्यं, सूत्रे अनेकम् इत्यस्ति, न एकम् अनेकं, सो मोर् देन् वन्। सामान्यतः समासे वयं किं वदामः, सुबन्तं सुबन्तेन, अतः द्वयोर्द्वयोरेव समासः इति सामान्यनियमः। किन्तु बहुव्रीहिसमासे विशिष्य अनेकपदग्रहणसामर्थ्यात् कदाचित् बहुपदबहुव्रीहिः अपि भवति। सो स्पेसिफिकलि हि सेज़् मोर् देन् वन्, विच् केन् बि टु, विच् केन् बि मेनि आल्सो। So that is why in Bahuvrihi and also in Dvandva. So Anekam iti Bahuvrihau Dvandvecha Sambadhyate. Ataha Bahuvrihi Samase Kadachit Bahunam Prathamantanam Api Yugapat Samasaha Bhavati. Drishtam Purvameva Asmabhihi. Pancha Gavaha Dhanam Yasya Saha. Atra Panchanjas Gojas Dhana Su. So Anekam Prathamantam. त्रयाणां प्रथमान्तानां युगपत् बहुव्रीहि समासः भवति। पूर्वा, शाला, प्रिया, यस्य सः, त्रयाणाम् अपि बहुव्रीहिः कदाचित् भवति, सर्वत्र इति न, सामान्यतः द्वयोरेव अत्रापि समासः, किन्तु अनेकग्रहणसामर्थ्यात् कदाचित् बहुपदबहुव्रीहिः अपि भवति। अयमपि समानाधिकरणः एव, अर्थात् सर्वाणि पदानि प्रथमान्तानि एव सन्ति, अतः समानाधिकरणबहुव्रीहिः। द्विपदबहुव्रीहिः अपि अस्ति, बहुपदबहुव्रीहिः अपि अस्ति। अग्रिमं सूत्रमस्ति सप्तमी विशेषणे बहुव्रीहौ इति। सप्तमी विशेषणे इति प्रथमाविभक्तौ द्विवचनान्तं, बहुव्रीहौ इति सप्तमी, पूर्वम् इति अनुवर्तते, उपसर्जनं पूर्वम् इत्यस्मात् पूर्वम् इति अनुवर्तते। इदं पूर्वनिपातविधायकं सूत्रं, यथा उपसर्जनं पूर्वम् इत्यनेन सामान्यतः उपसर्जनस्य पूर्वनिपातः भवति। बहुव्रीहि समासे किम् उपसर्जनम्? इदानीम् ऊढः, रथः, येन सह, अत्र किम् उपसर्जनम्? कोऽपि वदति वा, बहुव्रीहि समासे ऊढः, रथः, येन सह इत्यत्र किम् उपसर्जनम्? मातङ्गि, ऊढ इस् पूर्वनिपद, विच् इस् उपसर्जन, ऊढ इस् उपसर्जन और् रथ इस् उपसर्जन। उपसर्जन संज्ञा कथम्, उपसर्जन संज्ञा कथं भवति? प्रथमानिर्दिष्टं समास उपसर्जनम्। अत्र प्रथमानिर्दिष्टं किम्? अनेकम्। अनेकं प्रथमान्तम्, हा, अनेकम् इत्यनेन किं गृह्यते अत्र? ऊढः, रथः, उभयमपि उपसर्जनं। बहुव्रीहि समासे सर्वाणि पदानि उपसर्जनानि, बिकास् वि आर् सेयिङ्ग् अनेकं प्रथमान्तम्, अनेकपदेन समासे घटकानि सर्वाणि पदानि गृह्यन्ते, अतः ऊढः इत्यपि उपसर्जनं, रथः इत्यपि उपसर्जनं।
सो उपसर्जनं पूर्वम् इत्यनेन निर्णयः कर्तुं न शक्यते उभयोरपि उपसर्जनत्वात् अतः विशिष्टं सूत्रमस्ति बहुव्रीहि समासे सप्तमी विशेषणे बहुव्रीहौ तेन किम् उच्यते विशेषणवाचकं पदं पूर्वं भवति बहुव्रीहौ विशेषणवाचकम् अतः ऊढः रथः तत्र रथः इत्यस्य विशेषणं भवति ऊढः एवं सर्वत्र पश्यन्ति चेत् पीतम् अम्बरं तत्र अम्बरम् इति विशेष्यं पीत इति विशेषणं वीराः पुरुषाः पुरुषाः इति विशेष्यं वीराः इति विशेषणम् उद्धृतः ओदनः ओदनः विशेष्यः उद्धृतः इति विशेषणं विशेषणस्य पूर्वनिपातः भवति इति नियमः तत्र विशेषणं किं विशेष्यं किम् इत्यत्र केचन विचाराः सन्ति विल् डिस्कस् दट् सम् अदर् टैम् सो कदाचित् कृतमासीत् कथं परस्परविशेषणविशेष्यभावस्य निर्धारः इति किन्तु अनेन उच्यते सामान्यतः विशेषणं पूर्वं भवति यद्यपि उभयोः पदयोः उपसर्जनसंज्ञा भवति अनेन सूत्रेण सप्तमीविशेषणे बहुव्रीहौ इत्यनेन विशेषणवाचकस्य पूर्वनिपातः भवति अत एव रूपाणि सिद्ध्यन्ति अत्र अन्यदपि पदमस्ति सप्तमी इति सप्तम्यन्तं विशेषणं च बहुव्रीहौ पूर्वं स्यात् विशेषणं पूर्वं भवति इति तु अवगन्तुं शक्यते सप्तम्यन्तं कथं भवति समासः तु प्रथमान्तानामेव विहितः अनेकं प्रथमान्तं समस्यते सः बहुव्रीहिः इति प्रथमान्तानामेव समासः विहितः सप्तम्यन्तं कुतः भवति इति प्रश्नः सामान्यतः बहुव्रीहौ सप्तम्यन्तं न भवति अत एव ज्ञापकाद् व्यधिकरणपदो बहुव्रीहिः सामान्यतः बहुव्रीहिः समानाधिकरणः यत्र सर्वाणि पदानि प्रथमान्तानि भवन्ति किन्तु कदाचित् व्यधिकरणबहुव्रीहिः अपि भवति अर्थात् एकं पदं प्रथमान्तम् अपरं पदं सप्तम्यन्तं भवति कथं ज्ञायते अनेन सूत्रेणैव ज्ञायते यदि सप्तम्यन्तस्य बहुव्रीहिसमासः एव नास्ति तर्हि तस्य पूर्वनिपातः कथं कर्तुं शक्यते सो इन् द नार्मल् कोर्स् वी डोण्ट् हाव् सप्तम्यन्त इन् अ बहुव्रीहिसमास सो इन् सच् अ केस् यु केनाट् डू पूर्वनिपात सो सिन्स् पाणिनि सेस् सप्तम्यन्तस्य पूर्वनिपातः भवति इट् मीन्स् सप्तम्यन्तस्य समासः अस्ति अस्ति चेदेव तत्र पूर्वनिपातः भवति वा न वा इति चर्चा अतः अत एव ज्ञापकात् अस्मिन् सूत्रे सप्तम्यन्तस्य पूर्वनिपातः इति उक्तत्वादेव व्यधिकरणपदः बहुव्रीहिः सप्तम्यन्तस्यापि बहुव्रीहिः बहुव्रीहिसमासः भवति कण्ठे कालः यस्य सः इति उदाहरणं दीयते कण्ठे कालः कालः इत्यस्य ब्लाक् मार्क् इत्यर्थः सो ही हु हास् अ ब्लाक् मार्क् इन् हिस् नेक् कण्ठे कालः यस्य सः इति समासः तत्र कण्ठे काल इत्यस्ति कण्ठ नी काल सु बहु अनेकम् अन्यपदार्थे इत्यनेन बहुव्रीहिसमासः तत्र अन्यः अपि विशेषः अस्ति हलदन्तात् सप्तम्यात् संज्ञायाम् इति सूत्रम् हलदन्तात् हल् अदन्तात् इति पञ्चमी सप्तम्याः इति षष्ठी विभक्तिः संज्ञायाम् इति सप्तमी अलुक् उत्तरपदे अलुगुत्तरपदे इत्यधिकारः षष्ठाध्यायस्य तृतीयपादः उत्तरपदाधिकारः अलुक् उत्तरपदे अनेन अलुक् विधीयते लुगभावः विधीयते पूर्वपदात् समासस्य लुक् क्षम्यतां पूर्वपदात् सुप्रत्ययस्य लुक् न भवति उत्तरपदे परे कदा हलन्तात् अदन्ताच्च यदि पूर्वपदं हलन्तं भवति अथवा अदन्तं भवति अदन्तं नाम ह्रस्व अकारान्तम् इत्यर्थः तदा
सप्तमी विभक्ते है अलुक भवति उत्तरपदे परे उत्तरपदे इत्यधिकारः समस्तपदात् संज्ञायां बोध्यमानायां संज्ञायां इत्यस्ति सो संज्ञा इज अ नेम सो वी हैव सीन दैट इन मेनी टाइप केसेस दिक् संख्ये संज्ञायां व्हेन इट इज रेफरिंग टू अ स्पेसिफिक इंडिविजुअल एंड नॉट जस्ट इन जनरल सो तदा हलन्तात् अदन्ताच्च पूर्वपदात् विद्यमानायाः सप्तमी विभक्तेः अलुक् भवति इति सूत्रस्य सम्पूर्णः अर्थः यथा इदानीं कण्ठे कालः इति शिवस्य संज्ञा यथा नीलकण्ठः विषकण्ठः इत्यादि उच्यते एवं कण्ठे कालः इति शिवस्य संज्ञा संज्ञा अस्ति पूर्वपदे सप्तमी विभक्तिः अस्ति कण्ठ इति अदन्तं पूर्वपदम् अतः सप्तमी विभक्तेः अलुक् भवति कण्ठे कालः इत्येव रूपं कण्ठे कालः यस्य सः कण्ठे कालः शिवस्य इयं संज्ञा अत्र सप्तमी विशेषणे बहुव्रीहौ इत्यनेन सप्तम्यन्तस्य पूर्वनिपातः भवति हलदन्तात् सप्तम्या संज्ञायाम् इत्यनेन सप्तमी विभक्तेः अलुक् भवति कण्ठे कालः व्यधिकरण बहुव्रीहेः अन्यानि उदाहरणानि अत्र तत्र किमुक्तं सप्तमी विशेषणे बहुव्रीहौ इति उक्तत्वात् कदाचित् व्यधिकरण बहुव्रीहिः भवति इत्युक्तम् एकम् उदाहरणं दृष्टम् अन्यानि उदाहरणानि भाले चन्द्रः यस्य सः भालचन्द्रः यस्य भाले ललाटे चन्द्रः अस्ति सः भालचन्द्रः अत्र संज्ञात्वं नास्ति यतोहि शिवः अपि भालचन्द्रः गणेशस्यापि भालचन्द्रः इति व्यवहारः अस्ति देव्याः अपि भालचन्द्रा इति व्यवहारः अस्ति केवलं विशेषणं संज्ञा नास्ति इत्यतः अत्र अलुक् नास्ति भालचन्द्रः इत्येव समासः भवति कदाचित् तु तत्र यद्यपि वयं सप्तम्याः पूर्वनिपातः सप्तमी विशेषणे बहुव्रीहौ इत्यनेन सप्तमी विभक्तेः पूर्वनिपातः उक्तः कदाचित् तु सप्तम्याः परनिपातः अपि दृश्यते समस्तपदेषु यथा चक्रं पाणौ यस्य सः चक्रपाणिः प्रसिद्धं चक्रपाणिः इत्यत्र व्यधिकरण बहुव्रीहिः चक्रं पाणौ यस्य सः परशुः हस्ते यस्य सः परशुहस्तः चन्द्रः मौलौ यस्य सः चन्द्रमौलिः इत्यादि व्यधिकरण बहुव्रीहिसमासाः भवन्ति तत्र पूर्वनिपातः प्रयोगम् आश्रित्य वक्तव्यः सो वेर् इन् नार्मल् केसेस् यु हाव् इट् ओन्ली एस् द परपदम् एव तथा एव उदाहरणानि अधिकानि सन्ति विशिष्टप्रयोगेषु कण्ठे कालः इत्यादिषु पूर्वत्र प्रयोगः दृश्यते एवं बहुव्रीहिः द्वेधा समानाधिकरणबहुव्रीहिः व्यधिकरणबहुव्रीहिः इति प्रादिबहुव्रीहिः इत्यपि अस्ति यथा तत्पुरुषे प्रादिसमासः दृष्टः प्रादितत्पुरुषः एवं प्रादिबहुव्रीहिः अपि अस्ति तत्र वार्तिकेन अस्य समासस्य विधानं क्रियते प्रादिभ्यः धातुजस्य वाच्यो वाच उत्तरपदलोपः इति वार्तिकम् अस्ति कः अर्थः प्रादिभ्यः प्रपर इत्यादिभ्यः धातुजस्य प्रकृष्टं पतितानि इति उदाहरणं पश्यामः तत्र प्रादिभ्यः धातुजस्य समासः भवति वाच्यो वाच उत्तरपदलोपः इत्यपि उच्यते इट् इस् वेरि सिमिलर् टु द मध्यमपदलोपी समासः विच् वि सा शाकप्रियः पार्थिवः शाकपार्थिवः इत्यादिषु शाकपार्थिवादीनां सिद्धये उत्तरपदलोपः वाच्यः
इत्युक्ते पूर्वं कश्चित् समासः भवति तस्य पुनः समासे कृते पूर्व प्रथमसमासस्य यद् उत्तरपदं तस्य लोपः भवति इति अत्र प्रकृष्टं पतितानि प्रपतितानि इत्यत्र प्रादितत्पुरुषः यथा प्रगतः आचार्यः प्राचार्यः एवं प्रकृष्टं पतितानि प्रपतितानि इति समासः प्रपतितानि पर्णानि यस्य सः प्रादिभ्यः धातुजस्य उत्तरपदलोपः वाच्यः तस्य पुनः समासः भवति बहुव्रीहिसमासः तत्र उत्तरपदस्य लोपः भवति इत्यर्थः सो प्रपतितानि पर्णानि यस्य सः इति समासे कृते अर्थात् यस्य वृक्षस्य पर्णानि प्रकृष्टं पतितानि सो इन् मेनी केसेस् एस्पेशली इन् कोल्डर् क्लैमेट् In winter, all the leaves, the tree shed all their leaves so that the tree is very bare. Punaha vasantakale samprapte tatra paranani utpadyante. Evam yasya vrikshasya sarvani paranani patitani saha vrikshaha ityarthaha. Prapatitani paranani yasya saha iti vigrahe uttarapadasya nama patita ityasya lopaha vikalpena bhavati. Lope krite praparanaha. प्रपर्णः वृक्षः अथवा प्रपतितपर्णः वृक्षः प्रपतितपर्णः इत्यत्र विशेषः नास्ति सामान्यं बहुव्रीहिसमासः प्रकृष्टं पतितानि प्रपतितानि इति तत्पुरुषः प्रपतितानि पर्णानि यस्य सः प्रपतितपर्णः इति बहुव्रीहिसमासः प्रपर्णः इत्यत्र तु विशेषः अत्र प्रपर्णः इति पदद्वयम् अस्ति मध्ये पतित इत्यस्य लोपः अस्ति अत्र लोपः तु अनेन वार्तिकेन सिध्यति प्रादिभ्यः धातुजस्य वाच्यो वाच उत्तरपदलोपः इति समानरीत्या नञि बहुव्रीहिः अपि अस्ति नञः अस्त्यर्थानां वाच्यः वाच उत्तरपदलोपः नञि नञः अस्त्यर्थानाम् अस्त्यर्थैः सह समासः भवति अस्ति विद्यमानः इत्यादिभिः समासः भवति न विद्यमानः अविद्यमानः अविद्यमानः पुत्रः यस्य सः अपुत्रः अत्र विद्यमान इत्यस्य लोपः विकल्पेन भवति अविद्यमानपुत्रः इत्यपि अस्ति किन्तु अपुत्रः इति प्रयोगः एव सामान्यतः दृश्यते अपुत्रः इत्युक्ते नास्ति पुत्रः यस्य सः इति वा इति विग्रहः उच्यते सः तु साक्षात् विग्रहः न यतोहि नास्ति इति तिङन्तस्य समासः न भवति अविद्यमानः पुत्रः यस्य सः इति समासः तत्र विद्यमान इत्यस्य अनेन वार्तिकेन लोपः एवमेव सर्वत्र यत्र यत्र नञ् बहुव्रीहिसमासः भवति तत्र विद्यमानार्थकस्य पदस्य लोपः अस्माभिः अध्याह्रियते अनेन वार्तिकेन अवगतं प्रादिबहुव्रीहिः नञ् बहुव्रीहिः अतः अपुत्रः इति यदि समासस्य प्रयोगः अस्ति सः न पुत्रः अपुत्रः वा न अविद्यमानः पुत्रः अपुत्रः वा इति अर्थम् आश्रित्य विघ्नः वक्तव्यः विग्रहः वक्तव्यः एवमेव अविघ्नः इत्युक्ते न विघ्नः इति वा अथवा अविद्यमानः विघ्नः यस्य इति वा बहुत्र सन्देहः भवति नञ् समासे यत्र अ इति अस्ति तत्र अर्थम् आश्रित्य एव विग्रहः वक्तव्यः केवलं पदं दृष्ट्वा तत्पुरुषः वा बहुव्रीहिः वा इति वक्तुं न शक्यते समानरीत्या उत्तरपदलोपस्य अन्यः अपि समासः अस्ति तत्र मध्यमपदलोपी बहुव्रीहिः इति कदाचिदस्ति लघुसिद्धान्तकौमुद्याम् इदं न दीयते
किन्तु प्रसिद्धाः शब्दाः सन्ति गजाननः। गजाननः इत्युक्ते किम्? सामान्यतः विग्रहं किम् उच्यते? गजः इव आननं यस्य इति उच्यते चेत् अर्थः न युज्यते। तस्य मुखं गजः इव नास्ति, तस्य मुखं गजस्य मुखम् इव अस्ति इत्येव अर्थः विवक्षितः। अतः अत्र समासः कथं क्रियते? गजस्य आननं गजाननं, गजाननम् इव आननं यस्य सः इति विग्रहः। तत्र मध्यमस्य आननशब्दस्य, अत्र गजानन आनन इति समासः अस्ति, तत्र मध्यमपदलोपस्य मध्यमपदस्य लोपः क्रियते, गज आनन गजाननः इति भवति। अयं मध्यमपदलोपी बहुव्रीहिः इत्युच्यते। अत्रापि एकं वार्तिकमस्ति तत् सदृशमेव, तेन कारणेन भवति। अतः अत्र एतादृशशब्देषु अपि अर्थम् आश्रित्य विग्रहः वक्तव्यः, यथा हरिणाक्षी इति उच्यते। सो तत्रापि तस्य नेत्रे हरिणौ इव न, सो शी हर् ऐस् डोण्ट् रिसेम्बल् द डीर्, हर् ऐस् रिसेम्बल् द ऐस् आफ् द डीर्। अतः हरिणस्य अक्षिणी हरिणाक्षिणी, हरिणाक्षिणी इव अक्षिणी यस्याः सा हरिणाक्षी। तत्र केन सह तत्र उपमा दीयते इति चिन्तनीयं, सर्वत्र एवमेव न। यथा कमलनेत्रः इत्युक्ते किं? कमलस्य नेत्रे इव नेत्रे यस्य इति न, यतोहि कमलस्य नेत्रं न भवति। तत्र साक्षात् कमले इव नेत्रे यस्य सः कमलनेत्रः। हिस् ऐस् आर् डिरेक्ट्ली लैक् द लोटस्, द लोटस् इट् सेल्फ् इस् द उपमा फार् द ऐ। ओके, अत्र तु गजस्य आननम् इव आननं यस्य, अर्थम् आश्रित्य विग्रहः वक्तव्यः, समासे अर्थस्य प्राधान्यं सर्वत्र भवति। प्रश्नाः सन्ति वा? Since it is only saptami visheshane bahuvrihau, can we say ambara pitah na? Tatra pita iti visheshanam kila. Pitam ambaram yasya ityatra pita iti visheshanam. Atah visheshanasya purva nipatah bhavati. Pitambaraha ityeva rupam. Saptamyantam chet purva padam bhavati, athava visheshanam purvam bhavati. विशेषणत्वात् पीत इत्यस्य पूर्वनिपातः। नयि मध्ये एव बहुव्रीहिः वा? कः प्रश्नस्य आशयः नावगतः। शुभा भगिनि, शुभा भगिनि, प्रश्नस्य कः आशयः? नयि मध्ये एव बहुव्रीहिः वा इत्यस्य? ऐ थिङ्क् यु हव् टु अन्म्यूट् युवर् सेल्फ्। नमस्ते। सुपुत्रः इति पितरं वक्तुं शक्नुमः वा? आमां शक्यते। तत्र सु इत्युक्ते शोभनः इत्यर्थः। सो शोभनः पुत्रः यस्य सः सुपुत्रः भवति। अस्तु अस्तु, सः भवति। तत्र तु सामान्य बहुव्रीहिसमासः, केवलं सु इति अव्ययस्य शोभनार्थे विद्यमानस्य सु इत्यस्य प्रथमान्तस्य समासः इति, अनेकमन्यपदार्थे इत्यत्रैव समासः। नञ् समासे तु न पुत्रः यस्य सः इति वक्तुं न शक्यते। तत्र नञः साक्षात् पुत्रेण अन्वयः नास्ति,
पुत्रः अविद्यमानः इत्येव अर्थः अतः तथा बिट् सर्कल् भवति साक्षात् न पुत्रः यस्य सः इति वक्तुं न शक्यते यतोहि तत्र पुत्रः एव नास्ति अविद्यमानस्य पुत्रस्य न इति विशेषणं कर्तुं न शक्यते तत्र नयः विद्यमानेनैव नास्ति पुत्रः इत्येव अर्थः तत्र विवक्षितः अद्य सामान्यबहुव्रीहिः अथवा समानाधिकरणबहुव्रीहिः अनेकम् अन्यपदार्थे इति सूत्रेण भवति अनेकं प्रथमान्तम् अन्यपदार्थे विद्यमानं समस्यते इत्यर्थः तत्र द्वितीयार्थ तृतीयार्थ इत्यादि भेदाः सन्ति सर्वत्रापि समानाधिकरणं दृश्यते पूर्व उत्तरपदयोः व्यधिकरणबहुव्रीहिः तु सप्तमीविशेषणे बहुव्रीहौ इत्यत्र सप्तमीग्रहणात् ज्ञापकात् भवति विशेषणस्य बहुव्रीहौ पूर्वनिपातः इति सामान्यार्थः सप्तम्यन्तस्यापि बहुव्रीहौ पूर्वनिपातः भवति कण्ठे कालः यस्य सः कण्ठे कालः इति उदाहरणं दीयते प्रादिबहुव्रीहिः नै बहुव्रीहिः इत्यादिषु पूर्वं समासं कृत्वा तत्र उत्तरपदस्य लोपः क्रियते यथा प्रपतितपर्णः इत्यत्र पतित इत्यस्य लोपे प्रपर्णः इति अविद्यमानपुत्रः इत्यत्र विद्यमान इत्यस्य लोपे अपुत्रः इत्यादि भवति एतावत् दृष्टम् अग्रे श्वः अग्रे पठामः बहुव्रीहिसमासस्य विषये बहुव्रीहिसमासविधायकं सूत्रं सोदाहरणं विवृणुत शेषो बहुव्रीहिः इत्यत्र शेषपदस्य कः अर्थः व्यधिकरणबहुव्रीहौ किं ज्ञापकं तस्य उदाहरणं किं प्रश्नाः ततः एतेषां समासानां विग्रहवाक्यं लिखत पीतक्षीरः बालः पीताम्बरः विष्णुः अत्र नीलवर्णेन यत् पदं चिह्नितं तस्य विग्रहवाक्यं वक्तव्यम् अर्थम् आश्रित्य सो अन्यत् पदं तु अर्थ अवगमनार्थं दीयते अतः दत्तधनः याचकः दत्तधनः राजा कथं विग्रहः पतितफलः वृक्षः बहुफलः वृक्षः गजाननः कमलनेत्रः कार्यक्रमे निर्विघ्नं भूयात् कार्यक्रमः निर्विघ्नः भूयात् तत्र कथं विग्रहः भवति इति लेखनीयम् येनाक्षरसमाम्नायमधिगम्य महेश्वरात् कृत्स्नं व्याकरणं प्रोक्तं तस्मै पाणिनये नमः वाक्यकारं वररुचिं भाष्यकारं पतञ्जलिं पाणिनिं सूत्रकारञ्च प्रणतोऽस्मि मुनित्रयं नत्वा सरस्वतीं देवीं शुद्धां गुण्यां करोम्यहं पाणिनीयप्रवेशाय लघुसिद्धान्तकौमुदीम्